ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಕಾರ್ತಿಕ ಮಾಸದ ಕೊನೆಯ ಸೋಮವಾರ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾನು ತುಂಬ ಅಪರೂಪಕ್ಕೆ ಸಿಗುವ ಸಂಘಿಲಕೃತ ಉಮಾಮಹೇಶ್ವರ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಶಿವದೇವರ ಜೊತೆ ಉಮಾದೇವಿಯ ಆಶೀರ್ವಾದವೂ ಸಿಗ್ತದೆ. ಜೊತೆಗೆ ಶಶಿ ಅಂದರೆ ಚಂದ್ರದೇವರ ಆಶೀರ್ವಾದವೂ ಸಿಗ್ತದೆ. ಚಂದ್ರದೇವರ ಕೃಪೆಯಿಂದ ಮನಃಶಾಂತಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಅಷ್ಟೇ ಅಲ್ಲದೆ ಈ ಮಂತ್ರ ನ್ಯಾಯವನ್ನು ಒದಗಿಸಿಕೊಡ್ತದೆ, ಸಂಕಷ್ಟಗಳನ್ನು ನಾಶ ಮಾಡ್ತದೆ ಮತ್ತು ಆಹಾರದ ಕೊರತೆ ಜೀವನದಲ್ಲಿ ಬರದೇ ಇರುವ ಹಾಗೆ ನೋಡಿಕೊಳ್ತದೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ಶೈಲರಾಜಸ್ಯ ಜಾಮಾತಃ ಅನ್ನುವ ಪದಗಳು ಬಂದಿವೆ. ಶೈಲರಾಜ ಅಂದರೆ ಉಮಾದೇವಿಯ ತಂದೆಯಾದ ಹಿಮವಂತ ಮಹಾರಾಜರು ಮತ್ತು ಜಾಮಾತ ಅಂದರೆ ಅಳಿಯ ಅಂತ ಅರ್ಥ. ಯಾರು ಹಿಮವಂತರಾಜರ ಅಳಿಯರೋ ಅವರು ಶಿವದೇವರು, ಅಂದರೆ ಶೈಲರಾಜರ ಜಾಮಾತ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವರಲ್ಲಿ ಯಾರು ಗಂಗಾತಾಯಿಯ ಪುತ್ರ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಡಿ, ಭೀಷ್ಮ ಪಿತಾಮಹರು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮೋಹನ್ ರಾಮು. ಮೋಹನ್ ರಾಮು ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಹಿಮವಂತ ರಾಜರು ಯಾವ ಶಿಲೆಯ ಮಹಾರಾಜರು? A, Kanchenjunga, B, Meghalaya, C, Himalaya, D, Dhaulagiri. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸಂಘಿಲಕೃತ ಉಮಾಮಹೇಶ್ವರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಉಮಾಮಹೇಶ್ವರಾಭ್ಯಾಂ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಶೈಲರಾಜಸ್ಯ ಜಾಮಾತಃ ಶಶಿರೇಖಾವತಂಸಕಃ ನಮಸ್ತುಭ್ಯಂ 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 ಮಹೇಶ್ವರ. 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 ಶೈಲರಾಜಸ್ಯ ಜಾಮಾತಃ ಶಶಿರೇಖಾವತಂಸಕಃ। नमस्तुभ्यं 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 महेश्वरा। शैलराजस्य जामातः शशिरेखावतंसकः। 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 नमस्तुभ्यं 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 महेश्वरा।